हरि ओम। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुञ्च प्रणमामि पुनः पुनः। उपस्थिताः समेपि विद्वांसः गतसप्ताहमिव अस्मिन् सप्ताहेपि भवतां समेषां विदुषां पुरतः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुमहम् उपस्थितोऽस्मि। तत्र अद्य यथा मया सूचना दत्ता यद् चतुर्विंशतिः या कारिका वर्तते अथ च पंचविंशतिः या कारिका वर्तते, ताभ्यां कारिकाभ्यां या तयोः कारिकयोः व्याख्यानमद्य संकल्पितमस्ति। तत्र चतुर्विंशतिः या कारिका अस्ति यत्नेनानुमितोऽप्यर्थः कुशलैः अनुमातृभिः अभियुक्ततरैः अन्यैः अन्यथैव उपपद्यते। अनया कारिकया भर्तृहरिः इदमेव प्रतिपादयितुमिच्छति यद् सर्वं साध्यं न हि अनुमानेनैव भवितुमर्हति। तद्भिन्नमपि प्रमाणमस्ति। येन प्रमाणेन साध्यस्य सिद्धिः। यतोहि यदि सर्वं कार्यं सर्वं परमात्मकं ज्ञानम् अनुमानेनैव संभवति चेत् प्रमाणान्तराणां का आवश्यकता? प्रमाणान्तराणां वैयर्थ्यापत्तिः। अतः अवश्यमेव इदं स्वीकर्तव्यं यद् सर्वं कार्यं सर्वं साध्यं सर्वं प्रमेयं न हि मात्र अनुमान प्रमाणेनैव संभवति। तत्र पुनः पुनः भर्तृहरिः भेदं करोति यद् एवं न अहं कथयामि यद् अनुमान प्रमाणं नास्ति। अस्ति अनुमान प्रमाणं, किन्तु अनुमान प्रमाणेन तस्यैव साध्यस्य निश्चयः यह साध्यभूतः पदार्थः द्रव्यं वस्तु वा प्रत्यक्षात्मकं विद्यते। अथ च वेदशास्त्र विरोधी यह तर्कः वर्तते येन अनुमानेन येन तर्केण शास्त्र विरोधः वर्तते तेन तर्केण तस्य साध्यस्य निश्चयः नैव कर्तव्यः। अथ च एकः जनः अनुमानेन किञ्चित् साधयितुमिच्छति, त्वरितमेव अपरेण जनेन तस्य अनुमानस्य खण्डनं करोति। एवं रीत्या अनुमितस्यार्थस्य परेण खण्डनात् तर्केषु न कस्यचित् विश्वासः, तर्केषु न विश्वासः कर्तव्यः। एवं सति यत्र अदृष्ट पदार्थ विषयकः साध्यभूतः पदार्थः वर्तते यत्र च साध्यम् अदृष्टः तत्र अनुमानेन कार्यं न कदापि भवितुमर्हति। इदमेव प्रतिपादयति यद् यत्नेन अनुमितोऽपि अर्थः कुशलैः अनुमातृभिः अभियुक्ततरैः अन्यैः अन्यथैव उपपद्यते। अर्थात कुशलैः अनुमातृभिः यत्नेन अनुमितः अपि अर्थः अन्यैः अभियुक्ततरैः अन्यथा एव उपपद्यते इति पद्यस्य अन्वयः। कुशलैः अर्थात तर्क निपुणैः। कुशलैः इत्यस्य अर्थः वर्तते तर्क निपुणैः। अनुमातृभिः
अनुमान कर्तृवादिभिः यतनेन, यतनेन इत्यस्य तात्पर्यं यद निर्दुष्ट हेतु प्रयोग प्रयासेन, यतो हि अनुमितिं दूषयति दुष्ट हेतुरेव। अनुमिति दूषकाः बहवः दोषाः भवन्ति, एषां समेषां दोषाणां परिगणनं हेत्वाभास शब्देन भवति। एवं सति यतनेन अर्थात निर्दुष्ट हेतु प्रयोग प्रयासेन स्वरीत्या तदरीत्या अयं हेतुः निर्दुष्टः निर्दुष्ट हेतोः प्रयोगः जातः अस्मिन् अनुमानवाक्ये इति। अतः यतनेन निर्दुष्ट हेतु प्रयोग प्रयासेन साधितः अपि अर्थः दर्शन सिद्धांत विशेषः, साधितः अर्थः अर्थात दर्शन सिद्धांत विशेषः स्वपक्षे साधितः, परंच अन्यैः परैः जनैः अभियुक्ततरैः अभियोगे प्रतिवादे च यैः दक्षता लब्धा। अभियुक्ततरैः इत्यस्य अयमेव अर्थः, अभियोगे प्रतिवादे च यैः दक्षता लब्धा तैः वादिभिः स्वसिद्धांत स्थापनाय हेत्वन्तरस्य प्रयोगं कृत्वा पूर्वोक्तस्य अनुमानस्य खण्डनं कुर्वन्ति ते आचार्याः। एवं रीत्या एकेन जनेन स्वसिद्धान्तरीत्या यस्य साध्यस्य निश्चयः अनुमानेन कृतः, अपरः दार्शनिकः स्वसिद्धान्तरीत्या तेन अनुमानेन साध्यभूतं यद वस्तु तस्य खंडनं करोति। अर्थात वस्तु साधकं यदनुमानं, वस्तु साधकस्य मूलमस्ति, वस्तु सिद्धेः मूलमस्ति अनुमानं, तद मूलस्यैव खंडनं करोति। यद अस्य निश्चयः अनुमानेन न भवितुमर्हति। एवं सति यदि अनुमाने, एवं सति येषां पदार्थानां निश्चये अनुमानस्य स्थिरता नास्ति, येषां पदार्थानां निश्चये अनुमानस्य नैरन्तर्यं नास्ति, अनुमानस्य स्थिरता नास्ति, तेषां पदार्थानां निश्चयः अनुमानेन न कर्तव्यः इति भर्तृहरेः तात्पर्यम्। प्रायः अयं प्रवादः वर्तते यद भर्तृहरिः अनुमान प्रमाणस्य खण्डनं करोति, तदहं पुनः पुनः कथयामि यद भर्तृहरिः अनुमान प्रमाणस्य खण्डनं न करोति, अनुमान प्रमाणं स्वीकरोति, भर्तृहरिः अपि अनुमान प्रमाणं स्वीकरोति, परञ्च समेषां साध्यानां समेषाम् अभिलषितार्थानां पदार्थानां प्रमेयानां निश्चयः अनुमानेन न भवितुमर्हति। केचन एव पदार्थाः, केचन कानिचिदेव वस्तूनि अनुमानेन निश्चितानि भवन्ति, सर्वाणि वस्तूनि अनुमानेन निश्चितानि न भवन्ति इति भर्तृहरेः तात्पर्यम्। तत्र उदाहरणेन अयं विषयः स्पष्टो भविष्यति। तत्र भवन्तः जानन्ति यद् न्यायमते द्रव्यस्य लक्षणं कृतं वर्तते गुणाश्रयो द्रव्यम् इति द्रव्यस्य लक्षणमस्ति, गुणाश्रयः द्रव्यमिति इति तार्किकैः द्रव्यस्य लक्षणमुक्तम्। एवमेव अन्ये दार्शनिकाः
सांख्यादयः उक्तं गुणसमूहो द्रव्यम्। अत्रैव विचारणीयः विषयः वर्तते। न्याये उक्तं वर्तते यद् गुणाश्रयो द्रव्यम्, द्वितीयेन कथितं गुणसमूहो द्रव्यम्। आचार्यद्वयेनापि गुणस्यैव परिभाषां करोति, गुणस्यैव लक्षणं करोति, मात्र लक्षणे भेदः। गुणाश्रयो द्रव्यम् इदमपि द्रव्यस्यैव लक्षणं, गुणसमूहो द्रव्यम् इदमपि द्रव्यस्यैव लक्षणम्। अतः इति न हि केषाञ्चित् जनानां मतं, किन्तु लक्षणे भेदः वर्तते। गुणाश्रयो द्रव्यम् येषां लक्षणमस्ति तस्य इदं तात्पर्यं यद् गुणः विशेषणं द्रव्यञ्च विशेष्यं, यतो हि गुणः गुणि आश्रितः एव। गुणस्य कदापि स्वातन्त्र्येण सत्ता न भवति। गुणः यदा कदापि तिष्ठति तदा गुणि आश्रितः एव तिष्ठति। अतः तैः उक्तं गुणाश्रयो द्रव्यम्। परञ्च गुणाश्रयो द्रव्यम् इत्यत्र कथं लक्षणं भवितुमर्हति, तो तत्र तैः अनुमानं कृतं यद् गुणद्रव्ययोः गुणद्रव्ये अन्योन्यं भिन्ने। चिन्तयन्तु, गुणद्रव्ये अन्योन्यं भिन्ने तयोः विशेषण विशेष्यत्वात् इति अनुमानवचनमस्ति। गुणद्रव्ययोः गुणद्रव्ये अन्योन्यं भिन्ने तयोः विशेष विशेषण भावात्, अर्थात गुणद्रव्ययोः मध्ये भेदः अस्ति, यतो हि तयोः विशेष विशेषण भावः वर्तते। एतेन किम् आगच्छति, यद् यत्र कुत्रापि विशेष विशेषण भावः, अर्थात विशेष विशेषण भावः भेद साधकः। यथा गुणाश्रयो द्रव्यमित्यत्र गुणः विशेषणं द्रव्यञ्च विशेष्यम्, एवं सति गुणनिष्ठ प्रकारता निरूपिता विशेष्यता द्रव्ये वर्तते। यतः उभयोः मध्ये विशेष विशेषण भावः, अतः उभयोर्मध्ये भेदः अन्योन्य भिन्ने। गुणात् भिन्नः द्रव्यं, गुणात् भिन्नं द्रव्यं, द्रव्यात् भिन्नः गुणः इति। तो गुणद्रव्ये अन्योन्यं भिन्ने तयोः विशेष विशेषण तयोर् विशेषण विशेष भावात् इति। तो विशेषण विशेष भाव रूप हेतुना गुणद्रव्ययोः मध्ये परस्पर भेदः प्रतिपादितः नैयायिकैः। यथा राज्ञः राष्ट्रम्, राज्ञः राष्ट्रम् इत्यत्र राज्ञः विशेषणं, राष्ट्रस्य च विशेष्यम्। अतः राजन राष्ट्रयोर्मध्ये भेदः वर्तते उभयोः विशेष विशेषण भाव सत्वात्। परञ्च विचारणीयमिदं वर्तते यद् किं विशेष विशेषण भावं सर्वत्र भेद साधकं भवति, किं भेदे एव विशेष विशेषण भावः, अभेदे किं विशेष विशेषण भावः न भवितुमर्हति। तर्हि एवं नास्ति। अभेदेपि तत् अभेदेपि विशेष विशेषण भावः दृश्यते। अभेदेपि विशेष विशेषण भावः बहुषु स्थलेषु दृश्यते। यथा वृक्षाः वनम् इति। वृक्षाः वनम् इत्यत्र
वृक्षाः विशेषणं वनञ्च विशेष्यं, किन्तु वृक्षवनयोर्मध्ये कश्चन भेदः अस्ति। यतो हि वृक्षाणां समुदायः वनं, तो यतः वृक्षाणां समुदायः वनं भवति, अतः वृक्षवनयोर्मध्ये नास्ति कश्चन भेदः। तथापि यत्र वृक्षः वनम् इत्यत्र विशेष विशेषण भावः भवत्येव। एवमेव आम्रवृक्षाणां वनम् इत्यत्रापि वृक्षवनयोः मध्ये आमवृक्षवनयोर्मध्ये भेदाभावेपि विशेष विशेषण भावः आम्रवृक्षनिष्ठ प्रकारता निरूपित वननिष्ठा विशेषता दृष्टा एव, विशेषता अत्र दृश्यते एव। अतः यतः अभेदेपि विशेष विशेषण भावः दृश्यते, अतः इदं न वक्तुं शक्नुमः यद् यत्र कुत्रापि विशेष विशेषण भावः ययोः मध्ये विशेष विशेषण भावः तयोः मध्ये भेदः भवितव्यः एव। अतः विशेष विशेषण भावात् गुणद्रव्ये अन्योन्यं भिन्ने अन्योन्य भिन्नत्वस्य साधकम् अन्योन्य गुणद्रव्ययोः अन्योन्य या गुणद्रव्ययोः परस्पर भेदस्य साधकः विशेष विशेषण भाव रूपः हेतुः नास्ति। यतो हि यथा उदाहरणम् अहं दत्तवान् अस्मि, यद् आम्र वृक्षाणां वनम् इत्यत्र परस्पर भेदाभावेपि विशेष विशेषण भावः दृश्यते एव। अतः विशेष विशेषण भाव रूपः हेतुः ययोः मध्ये विशेष विशेषण भावः तयोः भेद साधकः न भवितुम् अर्हतीति अन्यैः जनैः तर्कः दत्तः। एवमेव चिन्तयन्तु यद् कस्यापि शब्दस्य द्वौ अर्थौ भवतः, एकः सामान्यः अर्थः, एकश्च विशिष्टः अर्थः। यथा रूप रस गंध स्पर्श इत्यादि ये 24 गुणाः सन्ति, तेषु गुणेषु यथा रूपस्य परिगणनं तथा गंधस्यापि परिगणनम्। उभयोः परिगणन दर्शनात् इदन्तु निश्चप्रचमेव यद् रूप गंधयोः मध्ये भेदः अस्ति। यदि रूपगंधयोः मध्ये भेदः न स्यात् तदा एकेनैव कार्यनिर्वाह संभवे द्वितीयस्य परिगणनस्य आवश्यकता नास्ति। एवं रीत्या अवश्यमेव रूपगंधयोः मध्ये भेदः अस्ति, किन्तु इति तु निश्चितं। परञ्च यदा सामान्यतया रूप शब्दस्य प्रयोगः क्रियते तदा तद् रूपपदं रूपत्वावच्छिन्नस्य बोधकम्। रूपत्वावच्छिन्नस्य यतः बोधकम्, अतः सर्वेषु रूपिषु रूपत्वेन तद् रूपं विद्यते एव। अतः रूपत्वेन उपस्थितिः रूपपदेन रूपत्वेन उपस्थितिः सामान्य उपस्थितिः सामान्य अर्थः। समेषु रूपिषु रूपत्वेन रूपं यतः विद्यते, अतः तस्य ज्ञानं सामान्येन। अतः रूप शब्दस्य रूपत्वेन यदा ज्ञानं भवति तदा तस्य सामान्यः अर्थः। किन्तु यदि कश्चन कथयति यद् चन्दनस्य गन्धः इत्यत्र चन्दनपदस्य
रूपत्वेन उपस्थिति चंदनस्य रूपत्वेन उपस्थिति न भवति, किंतु तद विशेष रूपत्वेन उपस्थिति। यतो हि चंदन निष्ठम रूपम चंदने एव तिष्ठति, न तो घटे तिष्ठति। घटनिष्ठम रूपम घटे एव तिष्ठति, न तो चंदने तिष्ठति। अतः चंदनेन यदा रूपस्य उपस्थितिः घटेन वा यदा रूपस्य उपस्थितिः तदा तच्च रूपम विशेषार्थम बोधयति, अर्थात चंदनम बोधयति चंदनम बोधयति अथवा घटस्य प्रत्यक्षं कारयति। एवं सति कस्यापि शब्दस्य द्वौ अर्थौ भवतः, एकः सामान्यः अर्थः, एकः विशिष्टः अर्थः। चंदन यथा मया उक्तं यत् यतः समेषु रूपिषु रूपत्वेन रूपं विद्यते, अतः रूपत्वावच्छिन्नेन यदा उपस्थितिः तदा तस्य सामान्यः अर्थः, किंतु यदा चंदनेन तस्य उपस्थितिः घटेन तस्य उपस्थितिः घटनिष्ठत्वेन तस्य उपस्थितिः तदा तस्य विशेषः अर्थः। एवं सति चंदनस्य गन्धः इति वाक्यमस्ति। चंदनस्य गन्धः इत्यत्र गन्धः विशेष्यं चंदनस्य च विशेषणं वर्तते। अत्र हि चंदननिष्ठं यदरूपं तस्यैव गन्धः, अतः चंदनगन्धयोर्मध्ये भेदः नास्ति। यच्च चंदनं विद्यते तस्यैव गन्धः, सः एव गन्धः। एवं रीत्या चंदनगन्धयोः मध्ये चंदननिष्ठ गंधस्य उपस्थितिः भवति, पुष्पनिष्ठ गंधस्य उपस्थितिः न भवति। एवं सति अत्र भवति विशेष विशेषण भावः, चंदनगंधयोर्मध्ये विशेष विशेषण भावः भवति। सत्यपि विशेष विशेषण भावे अत्र भेदः न प्रतीयते। एवं रीत्या इदं सत्यं भवति यद् विशेष विशेषण भावः ययोः पदार्थयोः मध्ये विशेष विशेषण भावः तयोः मध्ये भेद साधकः नास्ति। तो यदा भेद साधकः नास्ति विशेष विशेषण भावः, तदा कथं विशेष विशेषण भाव रूप हेतुना गुणद्रव्ययोः मध्ये परस्पर भेदः प्रतिपादितः वर्तते। कथं भेदः प्रतिपाद्यते? अतः एवं भूतं विपरीतं तर्कं दत्वा सांख्यैः गुणाश्रयो द्रव्यमिति लक्षणं परित्यज्य गुणसमूहो द्रव्यमिति लक्षणं कृतम्। यथा सुरभिचन्दनं सिंसिपावनम् अत्र अभेदः, अभेदेपि तत्र विशेष विशेषण भावः। एवं सति दर्शनान्तरे विशेष विशेषण भावः, विशेष विशेषण भावत्व रूपः यः हेतुः, सः हेतुः निर्दुष्ट हेतुः। परंच एषां मते विशेष विशेषण भावत्व रूपः हेतुः निर्दिष्ट हेतुः, सः एव हेतुः दर्शनान्तरे अनैकान्तिक रूपः यः हेत्वाभासः तेन हेत्वाभासेन ग्रसितः वर्तते। अतः एकः एव हेतुः केषाञ्चित् मते निर्दुष्ट हेतुः, सः एव हेतुः केषाञ्चित् मते
दुष्ट हेतु एवं रीत्या यद एकः एव हेतु निर्दुष्टः दुष्टश्च इत्युभयं भवितुमर्हति चेत तदा तेन हेतुना कस्य सिद्धिः अर्थात कदापि तेन हेतुना कस्यचित् पदार्थस्य सिद्धि न भवितुमर्हति। एवमेव द्वितीयं विशेषानुमानं वर्तते यद केषाञ्चित् मते शब्दः द्रव्यं केषाञ्चित् च मते शब्दः गुणम् येषां मते शब्दः द्रव्यं वर्तते ते अनुमाने नैव शब्दे द्रव्यत्वं साधयन्ति अथ च येषां मते शब्दः गुणः वर्तते ते अनुमाने नैव शब्दस्य गुणत्वं साधयन्ति शब्दे गुणत्वं साधयन्ति। यथा येषां मते शब्दः द्रव्यं वर्तते तन्मते अनुमानस्वरूपमस्ति शब्दो द्रव्यम् इंद्रिय साक्षात् संबंध ग्राहकत्वात् घटवत्। तो शब्दो द्रव्यम इंद्रिय साक्षात् संबंध ग्राहकत्वात् घटवत् अर्थात यतः घटो द्रव्यम वर्तते यथा घटः चक्षुषः साक्षात् संयोग संबंधेन ग्राह्यः भवति अतः द्रव्यम शब्दो द्रव्यम इंद्रिय साक्षात् संबंध ग्राहकत्वात् घटवत् इत्यस्य इदमेव तात्पर्यं यदि यथा घटः चक्षुषः साक्षात् संयोगेन संबंधेन ग्राह्यः भवति चक्षुरेन्द्रियस्य घटेन सह यदा साक्षात् संबंधः भवति तदा घटस्य प्रत्यक्षात्मकं ज्ञानम् यदि चक्षुरेन्द्रियस्य घटेन सह संबंधः न भवति चेत तदा न हि घटस्य प्रत्यक्षात्मकं ज्ञानं भवति। एवं सति यथा घटेन सह चक्षुरेन्द्रियस्य साक्षात् संयोग संबंध सत्वेन घटो द्रव्यं भवति तद्वदेव शब्दोपि द्रव्यमेव यतो हि शब्देन सह श्रवणेन्द्रियस्य साक्षात् संबंधः श्रवणेन्द्रियस्य शब्देन सह साक्षात् संबंधः वर्तते अतः शब्दोपि द्रव्यं भवितुमर्हति द्रव्यं भवितुमर्हति शब्दः न तु गुणः इति शब्दस्य द्रव्यत्ववादिनः आचार्याः अनुमानेन शब्दस्य द्रव्यत्वं साधयन्ति। एवमेव केषाञ्चित् मते शब्दः नित्यः केषाञ्चित् च मते शब्दः अनित्यः येषां मते शब्दः नित्यः वर्तते ते कथयन्ति शब्दः नित्यः श्रावणत्वात् शब्दत्ववत्। तो शब्दः नित्यः श्रावणत्वात् शब्दत्ववत् यत् शब्दत्वं किमस्ति जातिः जातौ नित्यत्वं वर्तते परंतु श्रावण प्रत्यक्षात्मकं कस्य भवति शब्दस्य शब्दत्वस्य श्रावण प्रत्यक्षात्मकं न भवति किंतु नियमः येन इंद्रियेण यस्य ज्ञानं तेनैव इंद्रियेण तन्निष्ठस्य गुणस्य तन्निष्ठायाः जातेश्च प्रत्यक्षात्मकं ज्ञानम् येन इंद्रियेण यस्य ज्ञानं तेनैव इंद्रियेण तन्निष्ठस्य रूपस्य तन्निष्ठायाः जातेश्च ज्ञानं या अथवा प्रत्यक्षात्मकं ज्ञानम् यतः शब्दः श्रवणेन्द्रियजन्य ज्ञान विषयः अतः शब्दनिष्ठाया जाति सापि श्रवणेन्द्रियजन्य ज्ञान विषया। तो यतः शब्दत्वनिष्ठा जाति ही श्रवणेन्द्रियजन्य ज्ञान विषया अस्ति नित्यत्वमपि तत्र वर्तते सर्वैः स्वीक्रियते यद्
जाति नित्या। तो नित्यायाः जातेः यथा उपलब्धि श्रवणेन्द्रियेण भवति तदवत् शब्दस्यापि उपलब्धि श्रवणेन्द्रियेण भवति। तो यदि श्रवणेन्द्रियेण उपलब्धा या जाति सा जाति यदि नित्या भवितुमर्हति तदा श्रवणेन्द्रियेण उपलब्धः यः शब्दः सः शब्दः कथं न नित्यः भवितुमर्हति इति अनुमानेन शब्दे नित्यत्वं साधयन्ति। परञ्च येषां मते शब्दः अनित्यः वर्तते तन्मते अनुमानस्य स्वरूपं भिन्नमस्ति। तत् कथयन्ति ते कथयन्ति शब्दः अनित्यः। शब्दः अनित्यः सामान्यवत्वे सति अस्मदादि बाह्येन्द्रिय प्रत्यक्षजन्यत्वात् घटवत्। यद वस्तु यच्च द्रव्यम् अस्मन्निष्ठं यद बाह्येन्द्रियं शरीरनिष्ठं या शरीरनिष्ठानि यानि शरीर संबंधीनि यानि बाह्येन्द्रियाणि सन्ति तैः इंद्रियैः यस्य कस्यापि ज्ञानं भवति तत् सर्वम् अनित्यं भवति। यथा घटः पंच इंद्रियस्य लक्षणमेव उक्तं वर्तते यद शरीर संबंधी अतीन्द्रियम इंद्रियम। तो शरीर संबंधी अतीन्द्रियम इंद्रियम तो पंच बाह्य ज्ञानेन्द्रियाणि सन्ति। येषाम् इंद्रियाणां संबंधः शरीरेण सह वर्तते। शरीरस्य सत्ता सत्त्वे एव येषाम् इंद्रियाणामपि सत्ता भवति। यदि यदा शरीरस्यैव सत्ता न भवति शरीर सत्तायाः एव नाशः तदा येषाम् इंद्रियाणामपि व्यवहारः न भवति। न हि तत् शरीर संबंधी इंद्रियैः कस्यचित् द्रव्यस्य पदार्थस्य वा प्रत्यक्षात्मकं ज्ञानं भवितुमर्हति। एवं रीत्या शरीर संबंधीनि यानि बाह्य इंद्रियाणि सन्ति तैः इंद्रियैः येषामपि पदार्थानां द्रव्याणां वस्तूनां वा प्रत्यक्षात्मकं ज्ञानं भवति तत् सर्वं द्रव्यम् अनित्यं सः सर्वोऽपि पदार्थः सर्वमपि वस्तु अनित्यं वर्तते। यतः शब्दः अपि बाह्य ज्ञानेन्द्रिय यद बाह्य ज्ञानेन्द्रियं वर्तते श्रवणेन्द्रियमिति तेन बाह्य ज्ञानेन्द्रियेण श्रवणेन्द्रियेण शब्दस्य प्रत्यक्षात्मकं ज्ञानम् अतः शब्दः अनित्यः। उभय दृष्टान्तः वर्तते घटवतीति। यतः बाह्येन्द्रियेण चक्षुरेन्द्रियेण घटस्य प्रत्यक्षात्मकं ज्ञानं भवति अतः घटः अनित्यः घटस्तु अनित्यः वर्तते। तो यदि बाह्य चक्षुरेन्द्रियेण प्रत्यक्षीभूतः घटः अनित्यः यथा तद्वत् बाह्य ज्ञानेन्द्रियेण श्रवणेन्द्रियेण प्रत्यक्षीभूतः शब्दः अपि अनित्यः। एवं रीत्या एकेन तर्केण एकेन दार्शनिकेन स्वरीत्या अनुमानस्वरूपं दत्वा शब्दस्य अनित्यत्वं साध्यते। अन्यैश्च दार्शनिकैः मीमांसकादिभिः स्वरीत्या अनुमानस्वरूपं दत्वा शब्दस्य नित्यत्वं साधयन्ति। एवं रीत्या यः अन्यः तृतीयः जनः अस्ति तस्य विश्वासः कस्मिन् अनुमाने स्यात्? शब्दस्य नित्यत्व परके अनुमाने शब्दस्य अनित्यत्व परके अनुमाने वा? यतो हि स्वयमेव
यैः दार्शनिकैः शब्दस्य अनित्यत्वं स्वीकुर्वन्ति तैः एव दार्शनिकैः शब्दनिष्ठाया जातिः शब्दत्व जातिः घटनिष्ठाया जातिः घटत्व जातिः तस्याः जातेः नित्यत्वं स्वीकुर्वन्ति। तत्र कथं न इदं कथयन्ति यद् यथा घटस्य चक्षुरेन्द्रियेण बाह्य चक्षुरेन्द्रियेण ज्ञानेन्द्रियेण प्रत्यक्षात्मकं ज्ञानं जातं भवति अतः घटः अनित्यः तर्हि घटनिष्ठा जातेः अपि अनित्यत्वं वक्तव्यं यतो हि तस्यापि चक्षुरेन्द्रियेणैव प्रत्यक्षम्। यतो हि यथा नियमः वर्तते नियमस्वरूपम् अहम् उक्तवान् अस्मि येन इन्द्रियेण यस्य प्रत्यक्षात्मकं ज्ञानं तेनैव इन्द्रियेण तन्निष्ठरूपस्य तन्निष्ठायाः जातेश्च प्रत्यक्षात्मकं ज्ञानं भवति। तो घटस्य प्रत्यक्षात्मकं ज्ञानं बाह्येन्द्रियेण तस्य ज्ञानसत्वात् अनित्यं किंतु घटनिष्ठाया जातिः सापि बाह्य ज्ञानेन्द्रियेणैव प्रत्यक्षीभूता भवति तस्याः अनित्यत्वं कथं न स्वीकुर्वन्ति अवश्यमेव तस्याः अनित्यत्वं स्वीकर्तव्यं किंतु न ते स्वीकुर्वन्ति। एवं रीत्या एकस्मिन्नेव अनुमानस्वरूपवाक्ये भिन्नं भिन्नं तर्कं प्रदाय भिन्नं भिन्नं तर्कम् उपस्थाप्य एकः साध्यं साधयति अपरश्च साधितस्य साध्यस्य खण्डनं करोति। एवं रीत्या तर्केषु विश्वासः न कर्तव्यः इति भर्तृहरेः तात्पर्यम्। एवमेव जैमिनि व्यासादयः आचार्याः अपि उक्तवन्तः विरोधे तु अनपेक्षं स्यात् असतिः अनुमानम्। विरोधे तु अनपेक्षं स्यात् असति अनुमानम् अर्थात यत्र वेद विरोधी अनुमानं वर्तते येन अनुमानेन वेदस्य विरोधः भवति वेदेन श्रुत्या वा भिन्नं प्रतिपादनं भवति अनुमानेन च भिन्नस्य साध्यस्य सिद्धिः तत्र अनुमानस्य त्यागः कर्तव्यः श्रुतेः त्यागः न कर्तव्यः। तदेव कथयति विरोधे तु अनपेक्षं स्यात् असतिः अनुमानम् इति मीमांसासूत्रं वर्तते। एवमेव ब्रह्मसूत्रमपि वर्तते द्वितीय अध्यायस्य प्रथमपादस्य एकादशात्मकं सूत्रं तर्का अप्रतिष्ठानात्। तर्काप्रतिष्ठानात् इत्यस्य इदं न तात्पर्यं यद् अनुमानप्रमाणं नास्ति। अनुमानप्रमाणमस्ति किन्तु तर्केण दृष्टपदार्थस्य निश्चयः तो भवितुमर्हति किंतु अदृष्ट पदार्थस्य निश्चयः कदापि तर्केण न भवितुमर्हति। तर्केण अदृष्ट पदार्थस्य निश्चयः न कर्तव्यः। एवं सति प्रकृते यद प्रकरणं प्रचलति तच्च प्रकरणम् इदमेव वर्तते यद शब्द प्रयोगे धर्मः। प्रकरणम् इदमेव प्रचलति व्याकरण स्मृत्या इदमेव प्रतिपादितं भवति यद साधु शब्द प्रयोगे साधु शब्द ज्ञान पूर्वक प्रयोगे धर्मः इति स्मृति प्रतिपादितः अयं सिद्धान्तः। अस्य सिद्धान्तस्य निराकरणम् अस्य सिद्धान्तस्य खण्डनं साधु शब्दाः धर्म साधनं शिष्ट प्रयुक्तत्वात् इति अनुमानेन न खण्डनं कर्तव्यम् अनुमानेन न निराकरणं कर्तव्यम्। यतो हि यत्र अनुमान शास्त्रयोश्च यत्र
अनुमाने अनुमानस्य शास्त्रवचनस्य च परस्पर विरोधः तत्र शास्त्रवचनं श्रुतिमूलकम् अनुमानञ्च प्रत्यक्षमूलकम् तत्र प्रत्यक्षमूलकस्य अनुमानस्यैव परित्यागः कर्तव्यः शास्त्रमूलकस्य श्रुतिमूलकस्य सिद्धान्तस्य परित्यागः न कर्तव्यः। मदरीत्या इदमेव रहस्यं जैमिनी सूत्रस्य यद् विरोधे तु अनपेक्षं स्यात् असति हि अनुमानम्। यदा अनुमान श्रुति वचनयोः परस्पर प्रतिपादिते परस्परोपस्थापिते सिद्धान्ते पदार्थे द्रव्ये वा विरोधः वर्तते अनुमानेन अन्यस्य साध्यस्य निश्चयः वचनेन तु श्रुतिवचनेन तु तद् विरोधस्य साध्य तद् तस्य यः विरुद्धः पदार्थः तस्य निश्चयः भवति चेत् तदा अनुमानस्य त्यागः कर्तव्यः श्रुतिवचनस्य त्यागः श्रुत्या उपस्थापितस्य सिद्धान्तस्य त्यागः न कर्तव्यः इति तर्का प्रतिष्ठानात् इत्यस्यापि इदमेव तात्पर्यम्। इदानीं द्वितीया कारिका अग्रिमा कारिका वर्तते यद् परेषाम् असमाख्येयम् अभ्यासादेव जायते मणिरूप्यादि विज्ञानं तद्विदां नानुमानिकम्। अस्य पद्यस्य अन्वयः अस्ति परेषाम् असमाख्येयं मणिरूप्यादि विज्ञानं तद्विदाम् अभ्यासाद एव जायते नानुमानिकम्। अर्थात मण्यादि परीक्षा अनया इयमेव कारिका प्रमाणभूता अस्ति यद् वैयाकरणानां मते अभ्यासः अपि एकः प्रमाणम्। इयमेव कारिका प्रमाणभूता वैयाकरणानां मते अभ्यास प्रमाण विषये। यतो हि लोके दृश्यते यद् मण्यादि परीक्षकाणां दर्शनाभ्यासजन्य मण्यादिरूप विज्ञान मण्यादिरूप विषयक प्रत्यक्षानुभव दृष्टान्तेन ऋषीणां योगाभ्यासजन्य सूक्ष्मातीन्द्रियस्य धर्मादि विषयक ज्ञानस्य प्रत्यक्षानुभव रूपत्वम् उपपादयन् तस्य अनुमानिकत्वं निराकरोति अनया कारिकया आचार्य भर्तृहरिः। अर्थात ऋषीणां यद् ज्ञानं तस्मिन् ज्ञाने एव प्रमाणं किन्तु अनुमान ज्ञाने प्रमाणं न भवति। अनुमान अर्थात अनुमान ऋषिवचनयोः यत्र परस्पर विरोधः तत्र अनुमानं न तत्र न अनुमानं प्रमाणं किन्तु तत्र ऋषिवचनमेव प्रमाणं। तो परेषाम् अर्थात अन्येभ्यः असमाख्येयं बहवः एवं भूताः विषयाः भवन्ति एषां विषयाणां बोधनं वचसा न भवितुमर्हति। वचसा न भवितुमर्हति। यथा भवन्तः मृदुसंयुक्तं मृदुअन्नं भुङ्क्ते किन्तु तस्य मृदुता कीदृशी अस्ति इति अनुभवः तु भवतां भवति किन्तु तस्य वचसा प्रतिपादयितुं न शक्नुमः। स्वानुभूतिजन्यः यः विषयः मृदुविषयः तस्य वचसा प्रतिपादनं न शक्नोति। यतो हि यः मृदुअन्नस्य भोजनं करोति तस्य
मृदुतायाः अनुभवः तस्यैव भवति, अन्यस्य न भवति। अतस्य च प्रतिपादनं वचसा भवितुमपि न अर्हति। एवमेव कथयति असमाख्येयम्, अर्थात यह विषयः वचसा न प्रतिपादयितुं शक्नुमः, स्वयं संवेद्यमस्ति, किन्तु वचसा प्रतिपादन असमर्थभूतः सः विषयः। मणिरूप्यादि विज्ञानं तस्यैव उदाहरणं ददाति। मणिरूप्यादि विज्ञानं, मणिः रत्न रजतादिः, तो रत्न रजतादेः वास्तविक स्वरूप विषयकं विशिष्टम एकम ज्ञानम तेषामेव भवति, रत्नादि तत्व ज्ञानानाम एव भवति। अथ च तच्च ज्ञानम नहि एकदा एव भवति, किंतु शनैः शनैः अभ्यासात्, अर्थात पुनः पुनः दर्शनात्। यतो हि अभ्यासो नाम दीर्घकाल नैरंतर्य सत्कारा सेवितः दृढ़भूमिः। यद्यपि अस्मिन् योग सूत्रे दीर्घकाल नैरंतर्य सत्कारा सेवितः इति, तत्र दीर्घकाल इति, दीर्घकालेनैव दीर्घकालिकाभ्यासेनैव कस्यचिद् वस्तुनः यथार्थ स्वरूपस्य ज्ञानं भवति। मणिरजतादेः, मणि या रत्न रजतादेः यत् वास्तविकं स्वरूपं तस्य वास्तविकस्य स्वरूपस्य ज्ञानम् अनुमानेन न भवितुमर्हति, किन्तु अभ्यासादेव भवितुमर्हति। यदा पुनः पुनः दर्शन रूप अभ्यासः जायते, अभ्यासं करोति, तदैव तस्य वास्तविकस्य ज्ञानं भवति इति कारिकायां ये शब्दाः आगताः, तेषां शब्दानाम् इदं तात्पर्यम्। परञ्च अस्य निष्कर्षः अयं वर्तते यद् पर्वतः वह्निमान् धूमात् इति। अत्र संशयलेशः नास्ति यद् धूमहेतुना अप्रत्यक्ष पर्वतरूपे अधिकरणे धूमहेतुना अप्रत्यक्षभूतः यः वह्निः तस्य वह्नेः अनुमानं भवति, किंतु वह्निधूमयोः मध्ये यत् साहचर्य दर्शनम् एन साहचर्य दर्शनेन व्याप्तिः गृहीता भवति, तत्तु किम्? प्रथम दर्शनेनैव वह्निधूमयोः वह्निधूमयोः यत् साहचर्य दर्शनं तत् प्रथम दर्शनेनैव, प्रथम साहचर्य दर्शनेनैव किं व्याप्तिः वह्निधूमयोर्मध्ये व्याप्तिः गृहीता भवति। सर्वैः स्वीक्रियते यद् वह्निधूमयोः प्रथम दर्शनेनैव व्याप्तिः गृहीता न भवति, अन्यथा महानसादौ एव तस्य अनुमानं स्यात्। एवं सति यदा वह्निधूमयोः पुनः पुनः साहचर्य दर्शनं भवति, तदा एव तयोर्मध्ये व्याप्तेः ज्ञानं भवति। एवमेव तत्त्वमसि इत्यादि वेदांत वाक्यानां यत् तथ्यं वर्तते जीव ब्रह्मणोः ऐक्य प्रतिपादनम्, जीव ब्रह्मणोः जीवात्मनोः ऐक्योपस्थापनम्, किंतु किं वाक्य श्रवणेनैव जीव ब्रह्मणोः मध्ये ऐक्यं भवति,
तत्त्वमसीति वाक्य श्रवणेनैव किं भवति न हि सकृत उक्ति मात्रेण उभयोः ऐक्यम् किंतु यदि एवं स्वीक्रियते कि यद वाक्य श्रवणे तत्त्वमसि इत्यादि वाक्यानां श्रवण मात्रेणैव उभयोः ऐक्यस्य ज्ञानं चेत् तदा तैत्तरीयके उपनिषदि अन्नमयः प्राणमयादिः आनंदमयः अन्नमयः प्राणमयादीनाम् अन्नमयः प्राणमयः इत्यादि श्रुतीनां नैरर्थक्यं स्यात् तस्माद्वा एतस्माद्वा विज्ञानात् आनंदमयः आत्मा आनंदमयः आनंदमयो अन्यतरः आत्मा आनंदमयः इति अन्योन्यतर आत्मा इति वचनेन आत्मनः मुख्यत्वं प्रतिपादयन्ति। आनंदमयोऽभ्यासात् इति आनंदमयस्य आनंदमयः शब्दः ब्रह्मपरः। यदि तत्त्वमसि इत्यस्य वाक्यस्य श्रवणेनैव ऐक्यस्य ज्ञानं स्यात् तदा एषां समासां श्रुतीनां समेषाञ्च वाक्यानां वैयर्थ्यापत्तिः स्यात्। अतः इदं तु निश्चप्रचमेव यदवह्निधूमयोः मध्ये या व्याप्तिः गृहीता सा व्याप्तिः न हि मात्र प्रथमदर्शनेनैव भवति। तत्त्वमसि इत्यादि वाक्येन यत् जीवब्रह्मणोः ऐक्यं सिद्ध्यति न हि सकृत श्रवण मात्रेण ऐक्यस्य सिद्धि किंतु अभ्यासात् भवति। एवमेव वर्णमाला वर्तते तत्र वर्णमालां शिक्षमाणानां बालानां वर्णमालायाः ज्ञानं न हि सकृत पठनेन भवति किंतु यदा पुनः पुनः सः पठनस्य अभ्यासं करोति तदा उत्तरोत्तरं स्फुटतरं दृढ़ं ज्ञानं तस्य बालकस्य जायते। एवं सति अभ्यासः किमस्ति कः अस्ति अभ्यासः तदेव योगसूत्रे उक्तं वर्तते यत् सतु दीर्घकाल नैरन्तर्य सत्कारा सेवितो दृढभूमिः अतः पौनः पुण्येन अनुष्ठानमेव क्रियायाः अभ्यावृत्तिरेव अभ्यासः। एवमेव मण्यादि परीक्षकाणां यत् मण्यादेः विशुद्ध स्वरूप विषयकं सूक्ष्मं विशिष्टं ज्ञानं तद मण्यादेः बहुकृत्वा दर्शनाभ्यासात् भवति न हि मणेः सकृत दर्शनादेव। प्रथम दर्शने मणेः सामान्यं स्थूलं च ज्ञानं भवति तावता तस्य शुद्धत्वाशुद्धत्व उत्तमत्वानुत्तमत्व विशेष विषयकं सूक्ष्मं ज्ञानं न भवति प्रथम दर्शने। अत पुनः मणेः पुनः पुनः बहुकृत्वा दर्शनं परिशीलनं यदा क्रियते तदा तद दर्शनाभ्यासात् सूक्ष्म विशेष विषयकं ज्ञानं प्रादुर्भवति। तद सूक्ष्मं विशेष विषयकं निर्दुष्टं ज्ञानं मणिज्ञानं स्वसंवेद्यं भवति न तु तत्परेभ्यः समाख्यातव्यं भवति। एवमेव तद विशेषरूपाख्यापकस्य शब्द विशेषस्य अप्रसिद्धेः। यतोहि मणेः या शुद्धता तस्याः शुद्धतायाः प्रतिपादनं कैर्वचोभिः कर्तव्यम् इति शब्दः एव नास्ति। अतः स्वसंवेद्यमेव एवमेव लोकव्यवहारेऽपि दृश्यते यद् मधु
द्राक्षासितादीनां भुज्यमानानां माधुर्य विशेषास्वादः प्रत्यक्षम् अनुभूयमानोऽपि परेभ्यः केनापि शब्देन निर्वचनीयः न भवति। विशेषास्वाद तारतम्याभिलापक शब्दस्य अनुपलम्भात् इति तात्पर्यं वर्तते। मधु द्राक्षासितादीनां रसा भुज्यमानानां माधुर्य विशेषास्वादः प्रत्यक्षम् अनुभूयमानोऽपि परेभ्यः केनापि शब्देन निर्वचनीयः कथनीयः प्रतिपादनीयः न भवति। कारणं विशेष स्वाद तारतम्य अभिलापक शब्दानाम् अभावात्। एवमेव अनेकानि उदाहरणानि वर्तन्ते, अनेकानि उदाहरणानि सन्ति। यैः उदाहरणैः इदं ज्ञायते यद् कस्यापि ज्ञानं न हि सकृत दर्शनेन भवति किन्तु पुनः पुनः अभ्यासे नैव भवति। एवमेव धर्मस्य ज्ञानं पुनः पुनः कर्मानुष्ठानेनैव भवति। धर्मस्य अनुभवः, धर्मस्य अनुभूतिः अंतःकरणे चेतसि पुनः पुनः अभ्यासेनैव भवितुमर्हति। अनुमानेन धर्मस्य ज्ञानं न भवितुम् अर्हति। एवं रीत्या धर्मस्य अनुभूत्यै यः मार्गः उपदिष्टः, वेदमार्गः उपदिष्टः, श्रुतिमार्गः उपदिष्टः, स्मृतिमार्गः उपदिष्टः, तेषु मार्गेषु पुनः पुनः या तेषां मार्गाणां पुनः पुनः अनुसरणेन एव तस्य ज्ञानं भवितुमर्हति, तस्य अनुभूतिः अन्तःकरणे भवितुमर्हति। अनुमानेन धर्मस्य ज्ञानं न भवितुमर्हति। एवं सति वैयाकरणरीत्या अभ्यासः अपि एकं प्रमाणम्। येन प्रमाणेन मण्यादेः वास्तविकं यत् स्वरूपं तस्य स्वरूपस्य ज्ञानं भवति। तत्र अनुमानेन मण्यादेः वास्तविक स्वरूपस्य ज्ञानं न भवितुमर्हति। शब्देन तु भवितुमर्हत्येव नहि, शब्द प्रमाणेन तु भवितुम् अर्हत्येव नहि। यतोहि सर्वेपि ग्राहकाः इदमेव मणिस्वामिनः इदमेव कथयन्ति यदस्माकं मणिः अतीव शुद्धा वर्तते। भवतु तस्मिन् मणौ सर्वविधा शुद्धता, परञ्च मणिस्वामिनः इदमेव कथयन्ति यदस्मिन् मणौ सर्वं शुद्धत्वमेव इति लोकव्यवहारः। अतः मण्यादेः यद्वास्तविकं स्वरूपं तस्य वास्तविकस्य स्वरूपस्य न हि मणेः सकृतदर्शनेन भवितुमर्हति, किन्तु पुनः पुनः अभ्यासादेव भवितुमर्हति। एवं रीत्या वैयाकरणानां निकाये अभ्यासः अपि एकं प्रमाणम्। एवं सति धर्मस्यापि ज्ञानं, धर्मस्यापि प्रत्यक्षात् धर्मस्यापि अनुभूतिः अभ्यासादेव भवति। अनुमानेन धर्मस्य ज्ञानं न भवितुमर्हति इति द्वितीयस्याः कारिकायाः तात्पर्यं वर्तते। अद्यहम् अत्रैव विरमामि। भवतां समेषां कृते धन्यवादाः यद् भवन्तः मां श्रुतवन्तः। श्वः कश्चित् विशेषः अवकाशः अस्ति। कश्चित्
किंचित विशेष कार्यमस्ति स्वः अतः अहम संयोजक महोदयान् उक्तवान् अस्मि यद स्वः अहम पाठं नैव पाठयिष्यामि, अनन्तरमेव यथा समये पाठं पाठयिष्यामि। तावत् भवतां समेषां धन्यवादाः। अथ च कार्तज्ञं बिभर्मि। साधुवादान् वितरामि। नमो नमः। धन्यवादाः।